याः ओषधी पूर्वायाता देवेभ्यस्त्रियुगं पुराः मनयिनु बभ्रूणामहं शतं धामानि सप्त च शतं वो अम्बधामानि सहस्रमुतवोरुहा अधाशतक्रत्वो यूयमिमं मे अगदं कृताः ओषधी प्रतिमोदध्वं पुष्पवती प्रसूवरी अश्वा इव सजित्वरीर्वीरुधा पारयिष्णवा ओषधीरिति मातरस्तद्वो देवीरुपब्रुवेः सनेयमश्वङ्गां वास आत्मानन्तव पूरुषाः अश्वत्थेवो निषदनं पर्णेवो वसतिष्कृताः गोभाज इल्किलासथयल् सनवथ पूरुषम् यत्रौषधीः समग्मतराजानः समिता विवाह विप्रस्स उच्यते भिषग्र्यक्षोहामीव चातनः अश्वावतीं सोमावतीमूर्त्ययन्ती मुदोजसम् आविथसि सर्पा ओषधीरस्मा अरिष्टतातये उच्छुष्मा ओषधीनाङ्गावो गोष्ठादिवेरते धनं सनिष्यन्तीनामात्मानन्तव पूरुषाः इष्कृतिर्नाम वो माताथो यूयं स्थनिष्कृती सीराः पतत्रिणीस्थनयदामयति निष्कृथा अतिविश्वाः परिष्ठाः स्तेन इव व्रजमक्रमू ओषधी प्राचुच्यवुर्यल्किञ्च तन्वोरपा यदि मा वाजयन्नहमोषधीर्हस्त आदधेः आत्मा यक्ष्मस्य नश्यति पुरा जीवगृभो यथा यस्यौषधी प्रसर्पथाङ्गमङ्गं परुष्परू ततो यक्ष्मं विबाधध्व उग्रो मध्यमशीरिवहाः सा कैयक्ष्मप्रपतचाषेण किकिदीविना साकं वातस्य ध्राहाज्या साकं नश्य निहाकया अन्या वो अन्यामवत्त्वन्यान्यस्या उपावताः ताः सर्वाः संविधाना इदं मे प्रावतावचा याः फलिनीत्याः अफलाः अपुष्पायाश्च पुष्पिणी बृहस्पतिप्रसूतास्तानो मुञ्चन् त्वं हसा मुञ्चन्तु मा शपथ्यादथो वरुण्यादुताः अथोऽयमस्य पट्बीशाल् सर्वस्मात् देवकिल्बिषाल् अवपतन्तीरवदन्दिव ओषधयस्परी यञ्जीवमश्नवामहैन सरिष्याति पूरुषाः या ओषधीः सोमराहाज्ञीर्बह्वीशतविचक्षणाः तासां त्वमस्युत्तमारङ्कामाय संहृदेः याः ओषधीः सोमराहाज्ञीर्विष्ठिताः पृथिवीमनू
बृहस्पति प्रसूता अस्यै सन्दत्तवीर्यं मावोरिषल् खनितायस्मै चाहं खनामि वा द्विपच्चतुष्पदस्माकं सर्वमस्त्वनातुरं याश्चेदमुपशृण्वन्ति याश्च दूरं परागता सर्वासङ्गत्यविरुधोऽस्यै सन्दत्तवीर्यम् ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै कृणोति ब्राह्मणस्तं राजन् पारयामसि त्वमुत्तमाः स्योषधे तव वृक्षाः उपस्तयाः उपस्थिरस्तु सोऽस्माकयोः अस्मा अभिदासति।